नमस्कारः मित्राणि। अद्य वयम् एकं सूक्तिं ज्ञातुं प्रयत्नं कुर्मः। आरब्धम् उत्तमजनाः न परित्यजन्ति। उत्तमजनाः आरब्धं कार्यं पूर्णं कुर्वन्ति, मध्ये एव न परित्यजन्ति इति अर्थः। इयं सूक्तिं भर्तृहरेः नीतिशतकात् स्वीकृतम् अस्ति। पूर्णश्लोकः ईदृशः अस्ति। प्रारभ्यते न खलु विघ्नभयेन नीचैः, प्रारभ्य विघ्नविहता विरमन्ति मध्याः, विघ्नैः पुनः पुनरपि प्रतिहन्यमानाः, आरब्धमुत्तमजनाः न परित्यजन्ति। प्रारभ्यते न खलु विघ्नभयेन नीचैः। सामान्यजनाः विघ्नाः भवन्ति इति एव चिन्तयित्वा कठिनकार्यं प्रारम्भमेव न कुर्वन्ति। प्रारभ्य विघ्नविहताः विरमन्ति मध्याः। मध्यमजनाः कठिनकार्यं प्रारम्भं कुर्वन्ति, यदि विघ्नः भवति तर्हि कार्यं परित्यजन्ति। विघ्नैः पुनः पुनरपि प्रतिहन्यमानाः, आरब्धम् उत्तमजनाः न परित्यजन्ति। परन्तु श्रेष्ठजनाः, उत्तमजनाः पुनः पुनः विघ्नाः भवन्ति चेदपि कार्यं न परित्यजन्ति, पूर्णं कुर्वन्ति। आरब्धं कार्यं मध्ये एव न परित्यजन्ति, पूर्णं कुर्वन्ति इति अर्थः। पुनः नूतनविषयं स्वीकृत्य आगमिष्यामि। तावत्पर्यन्तं नमस्कारः। पुनर्मिलामः।